ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ శ్రీ మాత్రే నమ మనం ఎన్నో దోషాలను తెలుసో తెలియకో చేస్తూనే ఉంటాం అలాంటి మన దోషాలను తొలగించి అమ్మవారి అనుగ్రహం మన మీద కలగాలని శంకరాచార్యులు మనకై రచించిన స్తోత్రం ఈ దేవ్యపరాధ క్షమాపణ స్తోత్రం ఈ స్తోత్రం పఠించిన లేదా విన్న అమ్మ మన అపరాధాలను మన్నించి తన కరుణను మన మీద కురిపిస్తుంది భావం కూడా తెలుసుకుంటే ఇంకా ఉత్తమము అని తెలియచెప్తున్నారు ఇందుకోసం నేను ఇంకొక వీడియో చేస్తాను అందులో మీరు భావం తెలుసుకోవచ్చు శుభమస్తు దేవ్యప్రాథ క్షమాపణ స్తోత్రం నోయంత్రం నో యంత్రం జానే మహో न चाह्वानं ध्यानं तदपि च न जाने स्तुतिकथाः न जाने मुद्रास्ते तदपि च न जाने विलपनं परं जाने मातस्त्वदनुसरणं क्लेशहरणं विधेरज्ञानेन द्रविणविरहेणालसतया विधेया शक्यत्वात् तव चरणयोर्याच्युतिरभूत् तदेतत् क्षन्तव्यं जननि सकलोद्धारिणि शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति पृथिव्यां पुत्रास्ते जननि बहवः सन्ति सरलाः परं तेषां मध्ये विरलतरलोहं तव सुतः मदीयोऽयं त्यागः समुचितमिदं नो तव शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति जगन्मातर्मातस्तव चरणसेवा न रचिता न वा दत्तं देवी द्रविणमपि भूयस्तव मया तदापि त्वं स्नेहं मयि निरुपं यत्प्रकुरुषे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति परित्यक्ता देवान् विधविधिसेवा कुलतया मया पञ्चाशीतेरधिकमपनीते तु वयसि इदानीं चेन्मातास्तव यदि कृपानापि भविता निरालम्बो लम्बोदरजननीकं कम्यामि शरणम् स्वपाको जल्पाको भवति मधुपाकोपमगिरा निरातङ्को रङ्को विहरति चिरं कोटिकनकैः तवा पर्णे कर्णे विशतिमनुवर्णे फलमिदं जनः को, को जानीते जननि जपनीयं जपविधौ चिताभस्मालेपो गरलमशनं दिक्पटधरो जटाधारी कण्ठे भुजगपतिहारी पशुपतिः कपाली भूतेशो भजति जगदीशैकपदवीं भवानी त्वत्पाणिग्रहणपरिपाटीफलमिदं न मोक्षाकाङ्क्षा न च विभववाञ्चापि च न मे न विज्ञानापेक्षा शशिमुखिसुखे चापि न पुनः अतस्त्वां संयाचे जननि जननं यात मम वै नृडानि रुद्राणि शिव शिव भवानीति जपतः नाराधितासि विधिना विविधोपचारैः किं कृतं वचोभिः श्यामे त्वमेव यदि किञ्चन मय्यनाथे दत्से कृपामुचितमम्ब परं तवैव आपत्सुमग्नस्मरणं त्वदीयं करोमि दुर्गे करुणार्णवे शिवे न तच्छठत्वं मम भावयेथाः क्षुदातृशार्ताः जननीं स्मरन्ति जगदम्बविचित्रमत्र किं परिपूर्णा करुणास्ति चेन्मयि अपराधपरम्परावृतं न हि माता समुपेक्षते सुतं मत्समपातकी नास्ति पापग्नी त्वत्समानही एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु इति श्रीमच्छङ्कराचार्यविरचितं देव्यपराधक्षमापणस्तोत्रम् सर्वं श्रीशिवार्पणमस्तु